नवरत्नमालिका हारनूपुरकिरीटकुण्डलविभीषितावयवशोभिनीं कारणेशवरमौलिकोटि परिकल्प्यमानपदपीठिकां कालकालफणिपाशबाण धनुरङ्गश्यामरुणमेखलां फालभूतिलकलोचनां मनसि भावयामि परदेवतां गन्धसारगणसारचारु नवनागवल्लिरसवासिनीं सान्ध्यरागमधुरा धराभरणसुन्दरान् न शुचिस्मितां मन्दरायतविलोचनाममल बालचन्द्रकृतशेखरीम् इन्दिरारमणसोदरीं मनसि भावयामि परदेवतां स्मेरचारुमुखमण्डलां विमलगण्डलम्बिमणिमण्डलां हारधामपरिशोभमान कुचभारभीरुतनुमध्यमां वीरगर्वहरनूपुरां विविधकारणे शवरपीठिकां मारवैरिसहचारिणीं मनसि भावयामि परदेवतां भूरिभारधरकुण्डलीन्द्रमणि बुद्धभूवलयपीठिकां वारिराशिमणिमेखलावलयव वह्निमण्डलशरीरिणीं वारिसारवहकुण्डलां गगनशेखरीं च परमात्मिकां चारुचन्द्ररविलोचनां मनसि भावयामि परदेवतां कुण्डलत्रिविधकोणमण्डलविहार शङ्गलसुमुल्लस पुण्डरीकमुखभेदिनीं च प्रचण्डभानुभासमुज्ज्वलां मण्डलेन्दुपरिवाहितामृतरङ्गिनीं मरुणरूपिणीं मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवतां वारणानमयूरवाह मुखदाहवारणपयोदरां चारणादिसुरसुन्दरी चुकुरशेखरी कृतपदाम्बुजां कारणाधिपतिपञ्चकप्रकृतिकारणा प्रथममातृकां वारणान्तमुखपारणां मनसि भावयामि परदेवतां पद्मकान्तिपदपाणिपल्लवयोपधरा नन सरोरुहां पद्मरागमणिमेखलावयल निविशोभितानि तम्बिनीं पद्मसम्भव सदाशिवान्तमय पञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम् आगमप्रणवपीठिकाममल वर्णमङ्गलशरीरिणीम् आगमावयशोभिनीमखिल वेदसारकृतशेखरीं मूलमन्त्रमुखमण्डलां मुदित नादबिन्दुनवयौवनं मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवतां कालिकातिमिर कुन्तलान्तघनभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिकावलय मल्लिकासुरभिसौरभां बालिका मधुरगण्डमण्डल मनोहरा ननसरोरुहां बालिकाचुरबालिकामखिल नायिका मनसि भावयामि देवतां नित्यमेव नियमेन जल्पतां भुक्तिमुक्तिफलदामभीष्टदां शङ्करेण रचितां सदे जपे नामरत्ननवरत्नमालिकाम् इति श्रीमत्परमहंसपरिव्रजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादाशिषस्य श्रीमच्छङ्करभगवतः कृतौ नवरत्नमालिका सम्पूर्णा।